అందరికీ నమస్కారం. భక్తి సంగీతానికి స్వాగతం. నా పేరు శారదా కామేశ్వరి. ఓం మహాగణాధిపతయే నమః. ఓం శ్రీమాత్రే నమః. ఓం శివాయ గురవే నమః. శ్రీ జగన్నాథ పంచకం. రక్తాంభోరుహదర్పభంజనమహా సౌందర్యనేత్రద్వయం ముక్తాహారవిలంబిహే మమకుటం రత్నోజ్వలత్కుండలం వర్షామేఘసమానनीलवपुषं ग्रैवेयहारान्वितं पार्श्वे चक्रधरं प्रसन्नवदनं नीलाद्रिनाथं भजे. पुल्लेन्दीवरलोचनं नवघनश्यामाभिरामाकृतिं विश्वेशं कमलाविलासविलसत् पादारविन्दद्वयं दैत्यारीं सकलेन्दुमण्डितमुखं चक्राब्जहस्तद्वयं वन्दे श्रीपुरुषोत्तमं प्रतिदिनं लक्ष्मीनिवासालयम्. उद्यन्नीरदनीलसुन्दरतनुं पूर्णेन्दुबिम्बाननं राजीवोत्पलपत्रनेत्रयुगलं कारुण्यवारां निधिं भक्तानां सकलार्तिनाशनकरं चिन्ताब्धिचूडामणिं वन्दे श्रीपुरुषोत्तमं प्रतिदिनं नीलाद्रिचूडामणिम्. नीलाद्रौ शङ्खमध्ये शतदलकमले रत्नसिंहासनस्थं सर्वालङ्कारयुक्तं नवघनरुचिरं संयुतं चाग्रजेन भद्राया वामभागे रथचरणयुतं ब्रह्मरुद्रेन्द्रवन्द्यं वेदानां सारमीशं सुजनपरिवृतं ब्रह्मतातं स्मरामि. दोर्भ्यां शोभितलाङ्गलं समुसलं कादम्बरीचञ्चलं रत्नाढ्यं वरकुण्डलं भुजबलैराक्रान्तभूमण्डलं वज्राभामलचारुगण्डयुगलं नागेन्द्रचूडोज्ज्वलं सङ्ग्रामे चपलं शशाङ्कधवलं श्रीकामपालं भजे. इति श्री जगन्नाथ पंचकं संपूर्णं शुभम्.